Keep your spine straight, close your eyes, take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in, hold it there. Om. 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 Om Shri Ganeshaya Namaha. Om Shri Saraswatyai Namaha. Om Shri Gurubhyo Namaha. Samasta Jana Kalyane Niratam Karunamayam Namami Chinmayam Devam Sadgurum Brahma Vidwaram Sadgurum Brahma Vidwaram Yo anta pravisya mama vacham imam prasuptam sanjeevayatya khila shakti dharasva dhamna अन्यांश हस्तचरण श्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Valmiki Ramayana session. We are in Balakanda, on the verge to finish it. Let us see how many verses of chapter 75. Chapter 75 we'll finish easily. Chapter 76 we can complete. And if that is also completed, then there's only one more chapter. 3 chapters to complete is a tougher thing. But if we keep a sankalpa, who knows? We can complete Balakanda today. Okay, so those who want to volunteer, please raise your hands. Maybe if we hold up a speed, we might, God knows. Chapter 75. Ramadasharathe Veera रामदाशरथे वीर Viryante Shruyate Bhutam वीर्यन्ते श्रूयतेऽद्भुतम् धनुषोभेदनं चैव धनुषो भेदनं चैव निखिलेन मया श्रुतम् निखिलेन मया श्रुतम् तदद्भुतमचिन्त्यं च तदद्भुतमचिन्त्यं च भेदनं धनुषस्तथा भेदनं धनुषस्तथा तच्छ्रुत्वाहमनुप्राप्तः तच्छ्रुत्वाहमनुप्राप्तः धनुर्गुह्यापरं शुभम् धनुर्गुह्यापरं शुभम् तदिदं घोरसङ्काशम् तदिदं घोरसङ्काशम् जामदग्न्यं महद्धनुः जामदग्न्यं महद्धनुः पूरयस्व शरेणैव पूरयस्व शरेणैव स्वबलं दर्शयस्व च स्वबलं दर्शयस्व च तदहन्ते बलं दृष्ट्वा तदहन्ते बलं दृष्ट्वा धनुषोऽप्यस्य पूरणे धनुषोऽप्यस्य पूरणे द्वन्द्वयुद्धं प्रदास्यामि द्वन्द्वयुद्धं प्रदास्यामि वीर्यश्लाघ्यमहं तव वीर्यश्लाघ्यमहं तव
तस्य तद्वचनं श्रुत्वा तस्य तद्वचनं श्रुत्वा राजा दशरथस्तदा राजा दशरथस्तदा षण्णवदनो दीनः षण्णवदनो दीनः प्राञ्जलिर्वाक्यमब्रवीत् प्राञ्जलिर्वाक्यमब्रवीत् तत्र रोषात् प्रशान्तस्त्वम् क्षत्ररोषात् प्रशान्तस्त्वम् ब्राह्मणश्च महातपाः ब्राह्मणश्च महातपाः बालानां मम पुत्राणाम् बालानां मम पुत्राणाम् अभयं दातुमर्हसि अभयं दातुमर्हसि भार्गवाणाङ्कुले जातः भार्गवाणाङ्कुले जातः स्वाध्यायव्रतशालिनाम् स्वाध्यायव्रतशालिनाम् सहस्राक्षे प्रतिज्ञाय सहस्राक्षे प्रतिज्ञाय शस्त्रं प्रक्षिप्तवानसि शस्त्रं प्रक्षिप्तवानसि अगेन शस्त्रं प्रक्षिप्तवानसि ओके till here रामदाशरथे वीर्यन्ते श्रूयतेऽद्भुतम् धनुषोभेदनं चैव निखिलेन मया श्रुतम् तदद्भुतमचिन्त्यं च भेदनं धनुषस्तथा तच्छ्रुत्वाहमनुप्राप्तः धनुर्गृह्यापरं शुभम् तदितं घोरसङ्काशम् जामदग्न्यं महद्धनुः पूरयस्व शरेणैव सबलं दर्शयस्व च तदहन्ते बलं दृष्ट्वा धनुषोऽप्यस्य पूरणे तद्वयुद्धां द्वन्द्वयुद्धं प्रदास्यामि वीर्यश्लाघ्यमहं तव तस्य तद्वचनं श्रुत्वा राजा दशरथस्तदा विषण्णवदनो दीनः प्राञ्जलिर्वाक्यमब्रवीत् क्षत्ररोषात् प्रशान्तस्त्वम् ब्राह्मणश्च महातपाः बालानां मम पुत्राणाम् अभयं दातुमर्हसि भार्गवाणाङ्कुले जातः स्वाध्यायव्रतशालिनाम् सहस्राक्षे प्रतिज्ञाय शस्त्रं प्रक्षिप्तवानसि Swadhyaya Yavrata is a good father. O Rama, O valiant son of Dasharatha, your prowess is reported to be marvelous, and your feat in the shape of breaking the bow of Lord Shiva has also been heard of by me in all its details. Breaking the bow in the way you have done is indeed marvelous and cannot even be conceived by others. Hearing of it, I have arrived here, taking another sacred vow. Therefore, fitting this great and terrible looking bow, received by me from Jamadagni, my father, with an arrow, simply draw it to its full length and demonstrate your might thereby. Having witnessed that strength of yours in drawing this bow too at full length, I shall offer you a single combat which will bring credit to your valor. Hearing that challenge of Parshuram, King Dasharath felt miserable and pulling a long face, forthwith spoke with folded hands as follows. Having given up your anger towards the Kshatriyas, you have since grown very calm, and being a Brahmana and a great ascetic too, you ought to give assurance of safety to my juvenile sons. Born in the line of Bhargavas, the science of Bhrigu, distinguished for their study of the Vedas and sacred vows, you have relinquished the arms, giving your word of honor in this behalf to Indra.
रामदाशरथे वीर वीर्यन्ते श्रूयतेऽद्भुतम् धनुषो भेदनं चैव निखिलेन मया श्रुतम् तदद्भुतमचिन्त्यम् च भेदनं धनुषस्तथा तच्छ्रुत्वाहमनुप्राप्तः धनुर्गुह्या परं शुभम् तदिदं घोरसङ्काशम् जामदग्न्यम् महद्धनुः पूरयस्व शरेणैव स्वबलं दर्शयस्व च तदहं ते बलं दृष्ट्वा धनुषोऽप्यस्य पूरणे द्वन्द्वयुद्धं प्रदास्यामि वीर्यश्लाघ्यमहं तव तस्य तद्वचनं श्रुत्वा राजा दशरथस्तदा विषण्णवदनो दीनः प्राञ्जलिर्वाक्यमब्रवीत् क्षत्ररोषात् प्रशान्तस्त्वं ब्राह्मणश्च महातपाः बालानां मम पुत्राणाम् अभयं दातुमर्हसि भार्गवाणां कुले जातः स्वाध्यायव्रतशालिनां सहस्राक्षे प्रतिज्ञाय शस्त्रं प्रक्षिप्तवानसि सत्वं धर्मपरो भूत्वा तत्त्वं धर्मपरो भूत्वा कश्यपाय वसुन्धराम् कश्यपाय वसुन्धराम् दत्त्वा वनमुपागम्य गत्वा वनमुपागम्य इन्द्रकृतकेतनः महेन्द्रकृतकेतनः मम सर्वविनाशाय मम सर्वविनाशाय प्राप्तस्त्वं महामुने सम्प्राप्तस्त्वं महामुने चैकस्मिन् हते रामे न चैकस्मिन् हते रामे सर्वे जीवामहे वयम् सर्वे जीवामहे वयम् भूवत्येवं दशरथे ब्रुवत्येवं दशरथे जामदग्न्यः प्रतापवान् जामदग्न्यः प्रतापवान् दीर्घ ब्रुवत्येवं दशरथे जामदग्न्यः प्रतापवान् ब्रुवत्येवं दशरथे जामदग्न्यः प्रतापवान् अनादृत्य तु तद्वाक्यम् अनादृत्य तु तद्वाक्यम् राममेवाभ्यभाषत राममेवाभ्यभाषत इमे द्वे धनुषी श्रेष्ठे इमे द्वे धनुषी श्रेष्ठे ये लोकाभिपूजिते दिव्ये लोकाभिपूजिते पूजिते दृढे बलवती मुख्ये दृढे बलवती मुख्ये कृते विश्वकर्मणा सुकृते विश्वकर्मणा सृष्टं सुरैरेकम् अनुसृष्टौ सुरैरेकम् अनुसृष्टं सुरैरेकम् अनुसृष्टौ सुरैरेकम् त्र्यम्बकाय युयुत्सवे त्र्यम्बकाय युयुत्सवे पुरघ्नन्नरश्रेष्ठ त्रिपुरघ्नन् नरश्रेष्ठ अग्नं काकुत्स्थयत्वया भग्नं काकुत्थय त्वया इदं द्वितीयं दुर्धर्षम् इदं त्विदीयं दुर्धर्षम् विष्णोर्दत्तं सुरोत्तमैः विष्णोर्दत्तं सुरोत्तमैः तदिदं वैष्णवं राम तदिदं वैष्णवं राम धनुः परपुरञ्जयम् धनुः परपुरञ्जयम् मानसारं काकुत्स्थ समानसारङ्काकुत्स्थ रौद्रेण धनुषा त्विदम् रौद्रेण धनुषा द्वितम् तदा तु देवताः सर्वाः तदा तु देवताः सर्वाः पृच्छन्ति स्म पितामहम् पृच्छन्ति स्म पितामहम्
Till here? तत्त्वं धर्मपरो भूत्वा कश्यपाय वसुन्धराम् तत्त्वावनमुपागम्य महेन्द्रकृतकेतनः मम सर्वविनाशाय सम्प्राप्तस्त्वं महामुने न चैकस्मिन् गते राम सर्वे जीवामहे वयम् ब्रुवत्येवं दशरथे जामदग्न्यः प्रतापवान् अनादृत्य तु तद्वाक्यम् राममेवाभ्यभाषत इमे द्वे धनुषी श्रेष्ठे दिव्ये पूजिते इमे द्वे धनुषी श्रेष्ठे दिव्ये लोकाभिपूजिते दृढे बलवती मुख्ये सुकृते विश्वकर्मणा अनुसृष्टं सुरैरेकं त्र्यम्बकायुत्सवे त्रिपुरघ्नं नरश्रेष्ठ भग्नं काकुत्स्थयत्वया इदं द्वितीयं दुर्धर्षं विष्णोर्दत्तं सुरोत्तमैः तदितं वैष्णवौ राम धनुः परपुरञ्जयम् समानसारं काकुत्स्थ रौद्रेण धनुषादिदम् तदा तु देवताः सर्वाः पृच्छन्ति स्म पितामहम् Tisma. Thank you, Lalita ji. Okay. As such as you set your mind on piety and gave away the dominion of the earth to sage Kashyapa, and retiring to the woods, took up your abode to Mount Mahendra, for my total annihilation, however, you have appeared here, O great sage, and we shall all cease to live, even if Ram alone is killed by you. Turning a deaf ear to his entreaty, however, even though Dasharatha prayed, as aforesaid, the glorious Parshuram, son of Jamadagni, continued to address Sri Ram alone and said, "These two excellent heavenly bows, one of which was broken by you the other day, the other being with me, strong, powerful, and foremost as they are, were adored by the whole world and was skillfully manufactured by Vishwakarma. One of them, which has been broken by you, O scion of Kakutstha, was handed over by the gods to Lord Shiva, the three-eyed divinity, eager to fight with the demon Tripura, and ultimately succeeded in killing him, O jewel among men. This second one, hard to prevail against, was given by the foremost of the gods to Lord Vishnu. This, which you behold in my hand, is the same bow of Lord Vishnu, which is able to reduce the enemy's stronghold or arm. Satvan dharma paro bhutva kashyapaya vasundhara tattvavanamupāgamya mahendra kritaketanaha मम सर्वविनाशाय सम्प्राप्तस्त्वं महामुने न चैकस्मिन् हते रामे सर्वे जीवामहे वयं ब्रुवत्येवं दशरथे जामदग्न्यः प्रतापवान् अनादृत्य तु तद्वाक्यं राममेवाभ्यभाषत इमे द्वे धनुषी श्रेष्ठे दिव्ये लोकाभिपूजिते दृढे बलवती मुख्ये सुकृते विश्वकर्मणा अनुसृष्टं सुरैरेकं त्र्यम्बकाय युयुत्सवे त्रिपुरघ्नं नरश्रेष्ठ भग्नं काकुत्स्थयत्वया इदं द्वितीयं दुर्धर्षं विष्णोर्दत्तं सुरोत्तमैः तदिदं वैष्णवं राम धनुः परपुरञ्जयम्. Number 15. क्षितिकण्ठस्य विष्णोश्च क्षितिकण्ठश्च विष्णोश्च क्षितिकण्ठस्य विष्णोश्च क्षितिकण्ठस्य विष्णोश्च क्षितिकण्ठस्य विष्णोश्च बलाबलनिरीक्षया बलाबलनिरीक्षया अभिप्रायन्तु विज्ञाय देवतानां पितामहः
देवतानां पितामहः विरोधं जनयामास विरोधं जनयामास तयोः सत्यवतां वरः तयोः सत्यवतां वरः विरोधे तु महद्युद्धम् विरोधे तु महद्युद्धम् अभवद्रोमहर्षणम् अभवद्रोमहर्षणम् शितिकण्ठस्य विष्णोश्च शितिकण्ठस्य विष्णोश्च परस्परजयैषिणोः परस्परजयैषिणोः तदा तु जृम्भितं शैवम् तदा तु जृम्भितं शैवम् धनुर्भीमपराक्रमम् धनुर्भी धनुर्भीमपराक्रमम् हुङ्कारेण महादेवः ओङ्कारेण महादेवः स्तम्भितोऽथ त्रिलोचनः कृत्वा स्तम्भितोऽथ त्रिलोचनः देवैस्तदा समागम्य देवैस्तदा समागम्य सर्षिसङ्घः चारणैः सर्षिसङ्घस्य चारणैः याचितौ प्रशमन् तत्र याचितौ प्रशमन् तत्र जग्मतुस्तौ सुरोत्तमौ जग्मतुस्तौ सुरोत्तमौ जृम्भितं तद्धनुर्दृष्ट्वा जृम्भितं तद्धनुर्दृष्ट्वा शैवं विष्णुपराक्रमैः शैवं विष्णुपराक्रमैः अधिकं मेनिरे विष्णुम् अधिकं मेनिरे विष्णुम् देवासर्षिगणास्तथा देवासर्षिगणास्तथा धनुरुद्रस्तु संक्रुद्धः धनुरुद्रस्तु संक्रुद्धः विदेहेषु महायशाः विदेहेषु महायशाः देवरातस्य राजर्षेः देवरातस्य राजर्षेः ददौ हस्ते ससायकम् ददौ हस्ते ससायकम् इदं च वैष्णवं राम इदं च वैष्णवो राम धनुः परपुरञ्जयम् धनुः परपुरञ्जयम् Do these seven, then we do the next. शितिकण्ठस्य विष्णोश्च बलाबलनिरीक्षया अभिप्रायन्तु विज्ञाय देवतानां पितामहः विरोधं जनयामास तयोः सत्यवतां वरः विरोधे तु महद्युद्धम् अभवत् रोमहर्षणं शितिकण्ठस्य विष्णोश्च परस्परजयेषिणोः तदा तु जृम्भितं शैवम् धनुर्भीमपराक्रमं ह्रूङ्कारेण महादेवः स्तम्भितोऽथ त्रिलोचनः देवतैस्तदा समागम्य सर्षिसङ्गस्य चारणैः याचितौ परमन् याचितौ प्रशमन् तत्र जग्मतुस्तौ जग्मतुस्तौ सुरोत्तमौ जृम्भितं तद्धनुर्दृष्ट्वा शैवं विष्णुपराक्रमैः अधिकं मेनिरे विष्णुं देवसर्षिगणास्तथा धनुरुद्रस्तु संक्रुद्धः विदेहेषु महायशाः देवरातस्य राजर्षः ददौ हस्ते ससायकम् इदं च वैष्णवो राम धनुः परपरञ्जयम् पुरञ्जय पुरञ्जयम् रुचिके भार्गवे प्रादात् ऋचिके भार्गवे प्रादात् विष्णुः सन्न्यासमुत्तमम् विष्णुः सन्न्यासमुत्तमम् रुचिकस्तु महातेजाः ऋचिकस्तु महातेजाः पुत्रस्या प्रतिकर्मणः पुत्रस्य प्रतिकर्मणः पितुर्मम ददौ दिव्यम् पितुर्मम ददौ दिव्यम्
जमदग्नेर्महात्मनः जमदग्नेर्महात्मनः न्यस्तशस्त्रे पितरिमे न्यस्तशस्त्रे पितरिमे तपोबलसमन्विते तपोबलसमन्विते अर्जुनो विदधे मृत्युम् अर्जुनो विदधे मृत्युम् प्राकृतां बुद्धिमास्थितः प्राकृतां बुद्धिमा स्थितः वधमप्रतिरूपन्तु वधमप्रतिरूपन्तु पितुः श्रुत्वा सुदारुणम् पितुः श्रुत्वा सुदारुणम् शत्रमुत्सादयं रोषात् क्षत्रमुत्सादयौ रोषात् जातं जातमनेकशः जातं जातमनेकषः पृथिवीं चाखिलां प्राप्य पृथिवीं चाखिलां प्राप्य कश्यपाय महात्मने कश्यपाय महात्मने यज्ञस्यान्ते ददौ राम यज्ञस्यान्ते ददौ राम दक्षिणां पुण्यकर्मणे दक्षिणां पुण्यकर्मणे दत्त्वा महेन्द्रनिलयः दत्त्वा महेन्द्रनिलयः तपोबलसमन्वितः तपोबलसमन्वितः श्रुत्वा तु धनुषो भेदम् श्रुत्वा तु धनुषो भेदम् ततो हन्धृतमागतः ततो हन्धृतमागतः तदेवं वैष्णवं राम तदैवं वैष्णवं राम पितृपैतामहं महत् पितृपैतामहं महत् क्षत्रधर्मं पुरस्कृत्य क्षत्रधर्मं पुरस्कृत्य गृह्णीष्वधनुरुत्तमम् गृह्णीष्वधनुरुत्तमम् योजयस्वधनुश्रेष्ठे योजयस्वधनुश्रेष्ठे शरं परपुरञ्जयम् शरं परपुरञ्जयम् यदि शक्तोऽसि काकुत्स्थ यदि शक्तोऽसि काकुत्स्थ द्वन्द्वन् दास्यामि ते ततः द्वन्द्वन् दास्यामि ते ततः ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चसप्ततितमः सर्गः हरि ओम् तत्सत् पञ्चसप्ततितमः सर्गः हरि ओम् तत्सत् रुचिके भार्गवे प्रादात् विष्णुः सन्न्यासमुत्तमम् रुचिकस्तु महातेजाः पुत्रस्य प्रतिकर्मणः पितुर्मम ददौ दिव्यम् जमदग्नेर्महात्मनः न्यस्तशस्त्रे न्यस्तशस्त्रे पितरिमे तपोबलसमन्विते अर्जुनो विधने मृत्युम् प्राकृतां बुद्धिमा स्थितः वधमप्रतिरूपन्तु पितुः श्रुत्वा सुदारुणम् I think somewhere I miss tune. Oh, sorry. No, going correct. Correct. क्षत्रमुत्सादयौ क्षत्रमुत्सादयौ रोषात् जातं जातमनेकषः पृथ्वीं चाखिलां प्राप्य कश्यपाय महात्मने यज्ञस्यान्ते ददौ राम दक्षिणां पुण्यकर्मणे दत्त्वा महेन्द्रनिलयः तपोबलसमन्वितः श्रुत्वा तु धनुषो भेदं ततो हन्धृतमागतः तदैवं वैष्णवं राम पितृपैतामहं महत् क्षत्रधर्मं पुरस्कृत्य गृह्णीष्वधनुरुत्तमम्
योजस्व धनुश्रेष्ठे शरं परपुरञ्जयं यदि शक्तोऽसि काकुत्स्थ द्वन्द्वं दास्यामि ते ततः। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चसप्ततितमः सर्गः। हरि ओम् तत्सत्। Okay. It is in fact equal in strength to the bow of Rudra, which was already yielded to your strength, O sign of Kakutstha, as will appear from the following anecdote. At that very time, when the demon Tripura was killed by Lord Shiva, all the gods approached and put a question to Brahma, the progenitor of the entire creation, with a view to ascertaining the relative strength and weakness of Lord Shiva, whose neck is marked with blue patch, and Vishnu. Reading the mind of the gods, Brahma, the foremost of the votaries of truth, for his part, sowed the seed of discord between the two divinities. As a sequel to that tension, a terrible and a thrilling combat actually ensued between Lords Shiva and Vishnu, who were eager to conquer each other. In the course of that combat, of course, the bow of Lord Shiva, possessed as it was of terrible strength, was rendered inoperative, and the three-eyed Lord Mahadev too struck motionless by the very roar of Lord Vishnu. The two foremost divinities came to terms on that occasion only when they were approached and entreated on that very spot by the gods, accompanied by hosts of rishis as well as charanas to compose their differences. Seeing the celebrated bow of Lord Shiva rendered inoperative as aforesaid by the prowess of Lord Vishnu, the gods, along with the hosts of rishis, assembled there, accounted Lord Vishnu superior to Lord Shiva. Feeling enraged, the most illustrious Lord Rudra, the god of destruction, thereupon delivered the bow, together with the arrows, into the hands of the royal sage Devarata, born in the line of Videha kings. Lord Vishnu, on the other hand, O Rama, made over the superb bow of his own, capable of subduing the enemy's stronghold, as a trust to Richika, the sign of sage Bhragu. The highly glorious Richika, in his turn, bestowed the heavenly gift on his own son, the high soul Jamadagni, my father, who was too good to retaliate a wrong and had therefore no use for it. Reckoning my father, who had given up the use of arms and was richly endowed with spiritual energy, earned through his austerities, as a common man, Arjuna, more popularly known by the name of Sahasrabahu, because of his thousand arms, caused his death. Hearing of my father's most cruel and unmerited death, I, for my part, uprooted more than once, as many as 21 times, out of indignation the Kshatriyas, even as they were born. Having acquired dominion over the entire globe in this way, I gifted it, O Rama, to the high soul sage Kashyapa of meritorious deeds by way of sacrificial fee at the end of a sacrifice which I performed in atonement for the great bath of blood. Nay, having made the gift, I took up my abode on Mount Mahendra, richly endowed with spiritual energy, owned through austerities in the meantime. However, I expeditiously arrived here from that distant place on hearing of the breaking of the bow. Placing above all else the noble duty of Kshatriya, which consists in accepting the challenge of a warrior to a duel in righteous cause, O Rama, take your hand, the celebrated and the superb, take in your hand the celebrated and superb bow belonging to Lord Vishnu, inherited by me through my father from my grandfather, and fit the arrow, capable of reducing the stronghold of an enemy, to this foremost of bows, provided you are equal to it, O sign of Kakutstha. Then alone I shall offer a single combat to you. Thus ends Canto 75 in the Balakanda of the glorious Ramayana of Valmiki, the work of Rishi and the oldest epic. समानसारङ्गाकुत्स्थ रौद्रेण धनुषा त्विदं तदा तु देवता सर्वाः पृच्छन्ति स्म पितामहं शितिकण्ठस्य विष्णोश्च बलाबलनिरीक्षया अभिप्रायं तु विज्ञाय देवतानां पितामहः विरोधं जनयामास
तयोः सत्यवतां वरः विरोधे तु महद्युद्धम् अभवद्रोमहर्षणम् शितिकण्ठस्य विष्णोश्च परस्परजयैषिणोः तदा तु जृम्भितं शैवम् धनुर्भीमपराक्रमम् ओङ्कारेण महादेवः स्तम्भितोऽथ त्रिलोचनः देवैस्तदा समागम्य सर्षिसङ्घस्य चारणैः याचितौ प्रशमं तत्र जग्मतुस्तौ सुरोत्तमौ जृम्भितं तद्धनुर्दृष्ट्वा शैवं विष्णुपराक्रमैः अधिकं मेनिरे विष्णुं देवाः सर्षिगणास्तथा धनुरुद्रस्तु संक्रुद्धः विदेहेषु महायशाः देवरातस्य राजर्षेः तदौ हस्तैर्ससायकम् इदं च वैष्णवौ राम धनुः परपुरञ्जयम् ऋचीके भार्गवे प्रादात् विष्णुः सन्न्यासमुत्तमम् ऋचीकस्तु महातेजाः पुत्रस्या प्रतिकर्मणः पितुर्मम ददौ दिव्यम् जमदग्नेर्महात्मनः सन्न्यस्तशस्त्रे पितरि मे तपोबलसमन्विते अर्जुनो विदधे मृत्युम् प्राकृतां बुद्धिमास्थितः वधमप्रतिरूपं तु पितुः श्रुत्वा सुदारुणम् क्षत्रमुत्सादयं रोषात् जातमनेकशः पृथिवीं चाखिलां प्राप्य कश्यपाय महात्मने यज्ञस्यान्ते ददौ राम दक्षिणां पुण्यकर्मणे दत्त्वा महेन्द्रनिलयः तपोबलसमन्वितः श्रुत्वा तु धनुषो भेदम् ततोऽहन्धृतमागतः तदेवं वैष्णवं राम पितृपैतामहं महत् तत्र धर्मं पुरस्कृत्य गृह्णीष्व धनुरुत्तमम् योजयस्व धनुश्रेष्ठे शरं परपुरञ्जयम् यदि शक्तोऽसि काकुत्स्थ द्वन्द्वं दास्यामि ते ततः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चसप्ततितमः सर्गः हरि ओम् तत्सत्. Let's dive into the next chapter immediately. Thanking Lord. Let's try to complete that chapter, which leaves us only with one chapter then to complete this standard. Let's do it. Chapter number 76. Shrutva tu jamadagnyasya श्रुत्वा तु जामदग्न्यस्य vakyam dasharathistada वाक्यं दाशरथिस्तदा गौरवाद्यन्त्रितकथः गौरवाद्यन्त्रितकथः दूराममथाब्रवीत् पितूरामाय मथाब्रवीत् कृतवानसि यत्कर्म कृतवानसि यत्कर्म कृतवानस्मि भार्गव श्रुतवानस्मि भार्गव अनुरुध्यामहे ब्रह्मन् अनुरुध्यामहे ब्रह्मन् तुरानृण्यमास्थितः पितुरान्रण्यमास्थितः वीर्यहीनमिवाशक्तम् वीर्यहीनमिवाशक्तम् क्षत्रधर्मेण भार्गव क्षत्रधर्मेण भार्गव अवजानासि मे तेजः अवजानासि मे तेजः पश्य मेऽद्य पराक्रमम् पश्य मेऽद्य पराक्रमम् इत्युक्त्वा राघवः क्रुद्धः इत्युक्त्वा राघवः क्रुद्धः भार्गवस्य वरायुधम् भार्गवस्य वरायुधम् शरञ्च प्रतिजग्राह शरं च प्रतिजग्राह हस्ताल्लघुपराक्रमः हस्ताल्लघुपराक्रमः आरोप्य स धनूरामः आरोप्य स धनूरामः शरं सज्जं चकारः शरौ सज्जं चकारः जामदग्न्यं ततो रामम् रामदग्न्यं ततो रामम्
रामः क्रुद्धो ब्रवीदिदम् रामः क्रुद्धोऽब्रवीदिदम् ब्राह्मणोऽसीति पूज्यो मे ब्राह्मणोऽसीति पूज्यो मे विश्वामित्रकृतेन च विश्वामित्रकृतेन च उदित्वा तस्माच्छक्तो न ते राम तस्माच्छक्तो न ते राम भोक्तुम् प्राणहरं शरम् वोक्तुम् प्राणहरं शरम् इमां वा त्वद्गतिं राम इमां वा तद्गतिं राम तपो बलसमर्जितान् तपोबलसमर्जितान् लोकानप्रतिमान् वापि लोकानप्रतिमान् वापि अनिष्यामीति मे मतिः अनिष्यामीति मे मतिः न ह्ययं वैष्णवो दिव्यः न ह्ययं वैष्णवो दिव्यः परपुरञ्जयः शरः परपुरञ्जयः मोघः पतति वीर्येण मोघः पतति वीर्येण बलदर्पविनाशनः बलदर्पविनाशनः परायुधधरं रामम् वरायुधधरं रामम् द्रष्टुं सर्षिगणासुराः द्रष्टुं सर्षिगणाः सुराः पितामहं पुरस्कृत्य पितामहं पुरस्कृत्य समेतास्तत्र सर्वशः समेतास्तत्र सर्वशः गन्धर्वाप्सरसश्चैव गन्धर्वाप्सरसश्चैव सिद्धचारणकिन्नराः सिद्धचारणकिन्नराः क्षराक्षसनागाश्च क्षराक्षसनागाश्च तद्द्रष्टुं महदद्भुतम् तद्द्रष्टुं महदद्भुतम् जडीकृते तदा लोके जडीकृते तदा लोके रामे वरधनुर्धरे रामे वरधनुर्धरे निर्वीर्योऽजामदग्न्योऽसौ निर्वीर्यो जामदग्न्योऽसौ रामो राममुदैक्षत रामो राममुदैक्षत तेजोभिर्गतवीर्यत्वात् तेजोभिर्गतवीर्यत्वात् जामदग्न्यो जडीकृतः जामदग्न्यो जडीकृतः रामं कमलपत्राक्षम् रामं कमलपत्राक्षम् मन्दं मन्दमुवाचः मन्दं मन्दमुवाचः Okay, you can do this. श्रुत्वा तु जामदग्न्यस्य वाक्यं दाशरथिस्तदा गौरवाद्यन्त्रिक्तकथः पितूराममथाब्रवीत् कृतवानसि यत्कर्म श्रुतवानस्मि भार्गव अनुरुध्यामहे ब्रह्मन् पितुराण्यमास्थितः वीरहीणमिवाशक्तम् क्षत्रधर्मेण भार्गव अवजानासि मे तेजः पश्य मेद्य पराक्रमम् क्रुद्धः सहस्रोऽप्य स धनुरः जामदग्न्यन्ततो रामम् रामः क्रुद्धोऽब्रवीदिदम् ब्राह्मणोऽसीति पूज्यो मे विश्वामित्रकृतेन च तस्माच्छक्तो न ते राम मोक्तुम् प्राणहरं शरम् इमां वा तद्गतिं राम तपोबलसमर्जितान्
लोकानप्रतिमान् वापि हनिष्यामीति मे मतिः न ह्ययं वैष्णवो दिव्यः शरः परपुरञ्जयः मोघः मोघः पतति वीर्येण बलदर्पविनाशनः वरायुधधरं रामं द्रष्टुं सर्षिगणाः सुराः पितामहं पुरस्कृत्य समेतास्तत्र सर्वशः गन्धर्वाप्सरसश्चैव सिद्धचारणकिन्नराः यक्षराक्षसनागाश्च तद्द्रष्टुं महदद्भुतम् जडीकृते तथा लोके रामे वरधनुर्धरे निर्वीर्यो जामदग्न्योऽसौ रामो राममुदैक्षत तेजोभिर्गतवीर्यत्वात् जामदग्न्यो जडीकृतः रामं कमलपत्राक्षम् मन्दमुवाचः Hearing the challenge of Jamadagni's son, Sri Ram, son of Dasharatha, who remained tongue-tied on that occasion, out of regard for his father, now spoke to Parshuram as follows. I have heard, O sign of Bhrigu, of the work that you have done. Intent on repaying the debt you owe to your father by avenging his death, we approve of it, O holy Brahmana. Since, however, you despise me, devoted as I am to the duty of Kshatriya, and therefore chary of speech in the presence of holy Brahmana like you, as powerless, as though lacking in virility, O sign of Bhrigu, pray, witness my glory and prowess today. Saying so and growing indignant, Shri Ram, a sign of Bhrigu, of swift prowess, seized the excellent weapon as well as the arrow from his hand, and further withdrew the divine energy of Parshuram, the sign of sage Bhrigu, stringing the bow. The celebrated Sri Ram set the arrow to the string. So the tradition goes. Getting angry, Sri Ram then spoke to Parshurama, son of Jamadagni, as follows. You are worthy of respect to me in that you are a Brahmana, and also because of your kinship with Vishwamitra, who is the maternal uncle of your father. Therefore I dare not hurl the deadly arrow at you, O Rama. I shall, as an alternative, take away, O Rama, your present capacity of unobstructed movement in all the three worlds, or put an end to your life to the peerless ethereal worlds, duly acquired by dint of asceticism. Such is my mind. This transcendent arrow of Lord Vishnu, capable as it is of reducing the stronghold of an enemy and crushing the might as well as the pride of an adversary by its unique power, never goes without hitting its mark. Placing Brahma, the progenitor of the entire creation, at their head, all the gods, accompanied by hosts of rishis, assembled there in the aerial cars in order to behold Sri Rama wielding the superb weapon of Lord Vishnu. Gandharvas and the celestial dancing girls, as well as Siddhas, Charanas, and Kinnaras, as also Yakshas, Augurs, and Nagas too, collected there in order to witness that great marvel. People gathered there, having been stunned at that time with the fear at the thought of the dire consequences that might follow from the show of valor on the part of Sri Ram. When Sri Ram took up the superb bow of Lord Vishnu, the celebrated Parshuram, son of Jamadagni, now rendered powerless, looked with wonder at Sri Ram. Dazed by the brilliance of Sri Ram, due to his having been rendered powerless, the son of Jamadagni spoke in a low tone as follows to Sri Ram, whose eyes resembled the petals of lotus. श्रुत्वा तु जामदग्न्यस्य वाक्यं दाशरथे सदा गौरवाद्यन्त्रितकथः पितु राममथाब्रवीत् कृतवानसि यत्कर्म श्रुतवानस्मि भार्गव
अनुरुध्यामहे ब्रह्मन् पितुरान्रण्यमास्थितः वीर्यहीनमिवाशक्तं क्षत्रधर्मेण भार्गव अवजानासि मे तेजः पश्य मेऽद्य पराक्रमम् इत्युक्त्वा राघवः क्रुद्धः भार्गवस्य वरायुधं शरं च प्रतिजग्राह हस्ताल्लघुपराक्रमः आरोप्य स धनुरामः शरं सज्जं चकारः जामदग्न्यं ततो रामः क्रुद्धो ब्रवीदिदं ब्राह्मणोऽसीति पूज्यो मे विश्वामित्रकृतेन च तस्मात् शक्तो न मे ब्राह्मणोऽसीति पूज्यो मे विश्वामित्रकृतेन च तस्मात् शक्तो न मे तस्मात् शक्तो न ते राम मोक्तुं प्राणहरं शरम् इमां वाक्वद्गतिं राम तपोबलसमर्जितान् लोकान् अप्रतिमान् वापि हनिष्यामीति मे मतिः न ह्ययं वैष्णवो दिव्यः शरः परपुरञ्जयः मोघः पतति वीर्येण बलदर्पविनाशनः वरायुधधरं रामं द्रष्टुं सर्षिगणासुराः पितामहं पुरस्कृत्य समेतास्तत्र सर्वशः गन्धर्वाप्सरसश्चैव सिद्धचारणकिन्नराः यक्षराक्षसनागाश्च तद्द्रष्टुं महदद्भुतं जडीकृते तदा लोके रामे वरधनुर्धरे निर्वीर्यो जामदग्न्योऽसौ रामो राममुदैक्षत तेजोभिर्गतवीर्यत्वात् जामदग्न्यो जडीकृतः रामं कमलपत्राक्षं मन्दं मन्दमुवाचः. Before the reading verses. काश्यपाय मया दत्ता काश्यपाय मया दत्ता यदा पूर्वं वसुन्धरा यदा पूर्वं वसुन्धरा विषये मे न वस्तव्यम् विषये मे न वस्तव्यम् इति मां काश्यपो ब्रवीत् इति मां काश्यपो ब्रवीत् सोऽहं गुरुवचः कुर्वन् सोऽहं गुरुवचः कुर्वन् सोऽहं गुरुवचः कुर्वन् पृथिव्यान्नवसे निशाम् पृथिव्यान्नवसे निशाम् तदा प्रभृति काकुत्स्थ तदा प्रभृति काकुत्स्थ कृता मे काश्यपस्यः वृता मे काश्यपस्यः तामिमां मद्गतिं वीर तामिमां मद्गतिं वीर हन्तुं नार्हसि राघव हन्तुं नार्हसि राघव मनोजवं गमिष्यामि मनोजवं गमिष्यामि महेन्द्रं पर्वतोत्तमम् महेन्द्रं पर्वतोत्तमम् लोकास्त्वप्रतिमा राम लोकास्त्वप्रतिमा राम निर्जितास्तपसा मया निर्जितास्तपसा मया चाहिताञ्छरमुख्येन जाहिताञ्छरमुखेन मा भूत्कालस्य पर्ययः मा भूत्कालस्य पर्ययः अक्षय्यं मधुहन्तारम् अक्षय्यं मधुहन्तारम् जानामि त्वां सुरेश्वरम् जानामि त्वं सुरेश्वरम् धनुषोऽस्य परामर्शात् धनुषोऽस्य परामर्शात् धनुषोऽस्य परामर्शात् instead of saying sia you are saying shia धनुषोऽस्य परामर्शात् धनुषोऽस्य परामर्शात् स्वस्ति तेस्तु परन्तप स्वस्ति तेस्तु परन्तप एते सुरगणाः सर्वे एते सुरगणाः सर्वे निरीक्षन्ते समागताः निरीक्षन्ते समागताः वामप्रतिमकर्माणम् त्वामप्रतिमकर्माणम्
अप्रतिद्वन्द्वमाहवे अप्रतिद्वन्द्वमाहवे न चेयन्तव काकुत्स्थ न चेयन्तव काकुत्स्थ पीडा भवितुमर्हति व्रीडा भवितुमर्हति त्वया त्रैलोक्यनाथेन त्वया त्रैलोक्यनाथेन यदहं विमुखीकृतः यदहं विमुखीकृतः शरमप्रतिमौ राम शरमप्रतिमं शरमप्रतिमौ राम मोक्तुमर्हसि सुव्रत मोक्तुमर्हसि सुव्रत मोक्षे गमिष्यामि शरमोक्षे गमिष्यामि महेन्द्रं पर्वतोत्तमम् महेन्द्रं पर्वतोत्तमम् तथा ब्रुवति रामेतु तथा ब्रुवति रामेतु जामदग्ने प्रतापवान् जामदग्ने प्रतापवान् रामो दाशरथिः श्रीमान् रामो दाशरथिः श्रीमान् विक्षेपशरमुत्तमम् चिक्षेपशरमुत्तमम् सहतान् दृश्य रामेण सहतान् दृश्य रामेण स्वान् लोकांस्तपसार्जितम् स्वान् लोकास्तपसार्जितान् स्वाल्लोकांस्तपसार्जितान् रामदग्न्यो जगामाशु जामदग्न्यो जगामाशु महेन्द्रं पर्वतो मम महेन्द्रं पर्वतोत्तमम् महेन्द्रं पर्वतोत्तमम् ततो वितिमिराः सर्वाः ततो वितिमिराः सर्वाः दिशश्चोपदिशस्तथा दिशश्चोपदिशस्तथा दुरासर्षिगणा रामम् सुरासर्षिगणा रामम् प्रशशंसुरुदायुधम् प्रशशंसुरुदायुधम् रामन्दाशरथिं रामः रामन्दाशरथिं रामः जामदग्न्यः प्रपूजितः रामदग्न्यः प्रपूजितः ततः प्रदक्षिणीकृत्य ततः प्रदक्षिणीकृत्य जगामात्मगतिं प्रभुः जगामात्मगतिं प्रभुः ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे षट्सप्ततितमः सर्गः हरि ओम् तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे सप्ततितमः सर्गः हरि ओम् तत्सत् काश्यपाय मया दत्त यदा पूर्वं वसुन्धरा विषये मे न वस्तव्यम् इति मां काश्यपो ब्रवीत् सोऽहं गुरुवचः कुर्वन् पृथ्वीं न वसने निशां तदा प्रभृति काकुत्स्थ पृथिव्यां नवसे पृथिव्यां नवसे निशां तदा प्रभृति काकुत्स्थ कृता मे काश्यपस्यः तामिमां मद्गतिं वीरा हन्तुं नार्हसि राघव मनोजवं महेन्द्रं पर्वतोत्तमं लोकास्त्वमप्रतिमा रामा निर्जितास्तपसा मया जाहिताञ्छरमुख्येन मा भूत्काल्यस्य पर्ययः अक्षय्यं मधुहन्तारं जानामि त्वं सुरेश्वरं धनुषोऽस्य परामर्शात् स्वस्तितेस्तु परन्तपः एते सुरगणाः सर्वे निरीक्षन्ते समागताः त्वामप्रतिमकर्माणम् अप्रतिद्वन्द्वमाहवे
न चेयन्तव काकुत्स्थ व्रीडा भवितुमर्हति त्वया त्रैलोक्यनाथेन यदहं विमुखीकृतः शरमप्रतिमं राम मोक्तुमर्हसि सुव्रत राम शरमोक्षे गमिष्यामि महेन्द्रं पर्वतोत्तमं तथा ब्रुवति रामे तु जामदग्ने प्रतापवान् रामो दशरथिः श्रीमान् रामो दाशरथिः श्रीमान् चिक्षेपशरमुत्तमम् सहन्तान् दृश्य रामेण सहतान् दृश्य रामेण स्वाल्लोकान् सपसार्जितान् जामदग्न्यो जगामाशु महेन्द्रं पर्वतोत्तमं ततो वितिमिराः सर्वाः दिशश्चोपदिशस्तथा सुरासर्षिगणा रामं प्रशशंसुहृदायुधं रामं दाशरथिं रामः जामदग्न्यस्य जामदग्न्यः प्रपूजितः ततः प्रदक्षिणीकृत्य जगामात्मगतिं प्रभुः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे षट्सप्ततितमः सर्गः हरि ओं तत्सत् Yes. When in the past the dominion of the earth was bestowed by me on sage Kashyapa, Kashyapa spoke to me as follows: You must no longer inhabit my dominion. Enjoined thus and obeying the command of my preceptor Kashyapa, I do not remain on earth at night from that time onward, inasmuch as a pledge has been taken by me to that effect before Kashyapa, which is a well-known fact, O Ram. Be pleased, therefore, O heroic scion of Prabhu, not to put an end to my present unhampered movement in all the three worlds. I shall retire to Mount Mahendra, the foremost of mountains, with the speed of thought. Peerless worlds have actually been earned by me by dint of asceticism. O Ram, put an end to my title to them by means of your superb shaft. Let there be no loss of time. From the fact of your having not only seized but also strung and drawn this bow of Lord Vishnu, which could be strung by none else, I conclude you to be no other than the imperishable Lord Vishnu, the Caesarean Lord of gods, the slayer of the demon Madhu. Let everything be well with you, O chastiser of foes. All these hosts of gods gathered together here are looking at you, whose deeds are incomparable and who are unrivaled in conduct. This powerlessness of mine in your presence, O scion of Kakutstha, cannot be a matter for shame to me, since I stand worsted by none else than the Lord of all the three worlds. Be pleased, O Ram of noble vows, to discharge your matchless arrow. On your having discharged the arrow, I shall return to Mount Mahendra, foremost of mountains. Even while Parshuram, son of Jamadagni, was speaking as aforesaid, the mighty and glorious Rama, son of Dasharatha, discharged the superb shaft. Finding his own prospective realms earned by dint of asceticism, ruined by Sri Ram, Parshuram, son of Jamadagni, immediately returned to Mount Mahendra, the foremost of mountains. Whereupon all the quarters, and even so the intermediate corners, intervening them, were rid of darkness. The gods, including the hosts of rishis, accompanying them, glorified Sri Ram, who stood with the uplifted bow. Having walked clockwise around Sri Ram, son of Dasharatha, the mighty Parshuram, son of Jamadagni, highly honored by Sri Ram, then retired to his own abode of Mount Mahendra. Thus ends Canto 76 in the Balakanda of the glorious Ramayana of Valmiki, the work of a Rishi and the oldest epic. This beautiful phase where Rama's avatar is shown is extremely rare in Valmiki Ramayana. So this is one of this Ishwari Leela presence like this. This is a rare feat. So we should remember, you write it somewhere, rare Ishwari Leela in Ramayana, in this, whatever we have done, because it is very, very rare. Only like this reference we got.
कश्यपाय मया दत्ता यदा पूर्वं वसुन्धरा विषये मे न प्रस्तव्यम् इति मां कश्यपो ब्रवीत्। सोऽहं गुरुवचः कुर्वन् पृथिव्यान्नवसे निशाम् तदा प्रभृति काकुत्स्थ कृता मे काश्यपस्यः। तामिमां मद्गतिं वीर हन्तुं नार्हसि राघव मनोजवं गमिष्यामि महेन्द्रं पर्वतोत्तमं। लोकास्त्वप्रतिमा राम निर्जितास्तपसा मया जहिताञ्छरमुख्येन मा भूत्कालस्य पर्ययः। अक्षय्यं मधुहन्तारं जानामि त्वां सुरेश्वरं धनुषोऽस्य परामर्शात् स्वस्ति ते स्तुत्परन्तप। एते सुरगणाः सर्वे निरीक्षं ते समागताः त्वामप्रतिमकर्माणम् अप्रतिद्वन्द्वमाहवे न चेयन्तव काकुत्स्थ व्रीडा भवितुमर्हति त्वया त्रैलोक्यनाथेन यदहं विमुखीकृतः। शरमप्रतिमौ राम मोक्तुमर्हसि सुव्रत शरमोक्षे गमिष्यामि महेन्द्रं पर्वतोत्तमं। तथा ब्रुवति रामे तु जामदग्ने प्रतापवान् रामो दाशरथि श्रीमान् चिक्षेप शरमुत्तमं। सहतां दृश्य रामेण स्वान् लोकांस्तपसार्जितान् जामदग्न्यो जगामाशु महेन्द्रं पर्वतोत्तमं। ततो वितिमिराः सर्वाः दिशश्चोपदिशस्तथा सुराः सर्षिगणा रामं प्रशशंसुरुदायुधं। रामं दाशरथिं रामः जामदग्न्यः प्रपूजितः ततः प्रदक्षिणीकृत्य जगामात्मगतिं प्रभुः। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे षट्सप्ततितमः सर्गः। हरि ओम् तत्सत्। With his krupa, we had a marathon of 2 chapters. Nevertheless, we have 1 more chapter remaining, which we will complete next week and enter directly into the Ayodhya Kandam, which is going to be a long Kandam, which we can enjoy. Okay, let's end so that the daily Gita people can take it over. And it's getting beautiful. Mahabharata is getting very beautiful. Please try to join Mahabharata. Today we have read some extremely rare verses on the Mahatmyam. How any kind of person, whatever sin, he gets purified because of Mahabharata. We did some excellent verses today. And we have reached 62nd chapter over there. So please join. And maybe if he wills, because of that Mahatmya's impact, like how we do Eknati Bhagavat, a feeling has come to do Mahabharata little by little every day, because that much glory of Mahabharata we read today. So much, so much. And last week was no class, but the week before, the 5th April class, we did introduction of Mahabharata. That chapter came, 59th chapter. And then how Vyasa was asked and how the narration. So the subject is getting entered now only. Those who have not attended that class anytime, please do join. Something miraculous is happening. Something unheard is happening. Where are we going to learn Vedas from, Upanishads from, where, Puranas from? What all is there and when are we going to do? And we feel life is so short. And today there was this verse that whatever is in Vedas, whatever is there to know, everything is Mahabharata. That's why it is called Panchama Veda. So please do join, because that is equivalent to the study of the Vedas, equivalent to the studies of Upanishads, equivalent to Puranas, equivalent to know whatever we want to know in this world. What is there in Mahabharata is nowhere anywhere else. And what's not there in Mahabharata is not going to be there. What's not there in the world is not there. So this kind of statements we have heard. Yadiha nasti tadanyatra. Yadiha asti tadanyatra. Yanne hasti nadra. This kind of verses we are there. So please join, because something powerful is happening on that front.
That's also on Sunday, just before this, India time, 2 o'clock. That class goes for even 2 hours. Today it was 1.5 hours, but sometimes it has gone for even 2.5 hours, depending upon how much portion we have to complete. Because after that, there is nothing till 5:30, so we take a lavishness of the time. Because 1 lakh verses we have, and we got that verse reference also, that where, who has counted. So in Mahabharata only where that verse has come, where it is said that there are 1 lakh verses of Mahabharata. So please join Mahabharata. It's amazing. Let's end today's session. One minute for the ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् श्रीसीतारामचन्द्रार्पणमस्तु. Hari Om everyone. Thank you for joining. Let's meet next Sunday. Thank you, Shati. Hari Om. Thank you.